नमोऽस्ते वासुदेवाय। अथ विंशोऽध्यायः। श्रीशुक उवाच। अतः परं लक्षादीनां प्रमाणलक्षणसंस्थानतो वर्षविभाग उपवर्ण्यते। जम्बूद्वीपोऽयं यावत् प्रमाणविस्तारस्तावता क्षारोदधिना परिवेष्टितो यथा मेरोर्जम्बावाख्यानलवणोदधिरपि ततो द्विगुणविशालेन लक्षाख्येन परिक्षिप्तो यथा परिखा बाह्योपवनेन लक्षो जम्बुप्रमाणो द्वीपाख्याकरो हिरण्मय उत्थितो यत्राग्निरुपास्ते सप्तजिह्वस्तस्याधिपतिः प्रियव्रतात्मज इद्मजिह्वः स्वं द्वीपं सप्तवर्षाणि विभज्य सप्तवर्षनामभ्य आत्मजेभ्य आकलय्य स्वयमात्मयोगेनोपरराम। शिवं यवसं सुभद्रं शान्तं क्षेमममृतमभयमिति वर्षाणि तेषु गिरयो नद्यश्च सप्तैवाभिज्ञाताः। मणिकूटो वज्रकूट इन्द्रसेनो ज्योतिष्मान् सुपर्णो हिरण्यष्ठीवो मेघमाल इति सेतुशैलाः। अरुणान् रमणाङ्गिरसी सावित्री सुप्रभाता ऋतंभरा सत्यंभरा इति महानद्यः। यासां जलोपस्पर्शन विधूतरजस्तमसो हंसपतंगोर्ध्वायन सत्याङ्गसंज्ञाश्चत्वारो वर्णाः। सहस्रायुषो विबुधोपमसन्दर्शनप्रजननाः। स्वर्गद्वारं त्रय्या विद्यया भगवन्तं त्रयीमयं सूर्यमात्मानं यजन्ते। रत्नस्य विष्णोरूपम् यः सत्यस्यर्थस्य ब्रह्मणः अमृतस्य च मृत्योश्च सूर्यमात्मानमीमहीति। लक्षादिषु पञ्चसु पुरुषाणामायुरिन्द्रियमोजः सहो बलं बुद्धिर्विक्रम इति च सर्वेषामौत्पत्तिकी सिद्धिरविशेषेण वर्तते। लक्षः स्वसमानेनुक्षुरसोदीनाव्रतो यथा तथा द्वीपोऽपि शाल्मलो द्विगुणविशालः समानेन सुरोदेनाव्रतः परिभ्रङ्क्ते। यत्र ह वै शाल्मलि लक्षायामा यस्यां वाव किल निलयमाहुर्भगवतश्छन्दस्तुतः पतत्रिराजस्य सा द्वीपभूतये उपलक्ष्यते। तद्द्वीपाधिपतिः प्रियव्रतात्मजो यज्ञबाहुः स्वसुतेभ्यः सप्तभ्यस्तन्नामानि सप्तवर्षाणि व्यभजस्वरोचनं सौमनस्यं रमणकं देववर्षं पारिभद्रमाप्यायनमविज्ञातुमिति। तेषु वर्षाद्रयो नद्यश्च सप्तैवाभिज्ञाताः। स्वरसः सत्शृङ्गो वामदेवः कुन्दो मुकुन्दः पुष्पवर्षः सहस्रश्रुतिरिति। अनुमतिः सिनेबाली सरस्वती कुहू रजनी नन्दाराकेति। तद्वर्षपुरुषाः श्रुतधर वीर्यधर वसुन्धरे सन्धर संज्ञा भगवन्तं वेदमयं सोममात्मानं वेदेन यजन्ते। स्वगोभिः पितृदेवेभ्यो विभजन् कृष्णशुक्लयोः प्रजानां सर्वासां राजान्धा सोमो न अस्त्विति। एवं सुरोदाद्बहिस्तद्विगुणः समानेनाव्रतो व्रतोदेन यथा पूर्वः कुशद्वीपो यस्मिन् कुशस्तम्भो देवकृतस्तद्वीपाख्याकरो ज्वलन इवापरः स्वसस्परोचिषा दिशो विराजयति। तद्वीपपतिः प्रियव्रतो राजन् हिरण्यरेता नाम स्वयं द्वीपं सप्तभ्यः स्वपुत्रेभ्यो यथा भागं विभज्य स्वयं तप आतिष्ठत्। वसुदान दृढरुचि नाभिगुप्त स्तुत्यव्रत विविक्त वामदेव नामभ्यः। तेषां वर्षेषु सीमागिरयो नद्यश्चाभिज्ञाताः। सप्त सप्तैव चक्रश्चतुःशृङ्गः कपिलश्चित्रकूटो देवानीक ऊर्ध्वरोमा द्रविड़ इति रसकुल्या मधुकुल्या मित्रविन्दा श्रुतविन्दा देवगर्भा व्रतच्युता मन्त्रमालेति। यासां पयोभिः कुशद्वीपौकसः कुशलकोविदाभियुक्तकुलकसंज्ञा भगवन्तं जातवेदस्वरूपिणं कर्म कौशलेन यजन्ते। परस्य ब्रह्मणः साक्षात् जातवेदोऽसि हव्यवाट्। देवानां पुरुषाङ्गानां यज्ञेन पुरुषं यजेति। तथा घ्रतोदाद्बहिः क्रौञ्चद्वीपो द्विगुणः स्वमानेन क्षीरोदेन परित उपकृप्तो व्रतो यथा कुशद्वीपो। घ्रतोदेन यस्मिन् क्रौञ्चो नाम पर्वतराजो द्वीप नाम निर्वर्तक आस्ते।
योऽसौ गुहप्रहरणोन्मथितनितं विकुञ्जोऽपि क्षीरोदेना सच्यमानो भगवता वरुणेनाभिगुप्तो बिभयो बभूव तस्मिन्नपि प्रयव्रतो घृतपृष्ठो नामाधिपतिः स्वे द्वीपे वर्षाणि 7 विभज्यतेषु पुत्रनामसु 7 रिक्थादान वर्षपान्निवेश्य स्वयं भगवान् भगवतः परमकल्याण यशस आत्मभूतस्य हरिश्चरणारविन्दमुपजगाम आमो मधुरो मेघपृष्ठः सुधामा भ्राजिष्ठो लोहिताडो वनस्पतिरिति घृतपृष्ठसुतास्तेषां वर्षगिरयः 7 नद्यश्चाविख्याताः शुक्लो वर्धमानो भोजन उपवर्हिणो नन्दो नन्दनः सर्वतो भद्र इति अभया अमृतौघा आर्यका तीर्थवती वृत्तिरूपवती पवित्रवती शुक्लेति यासामम्भः पवित्रममलमुपयुञ्जानाः पुरुषऋषभ द्रविड़ देवक संज्ञा वर्ष पुरुषा आपोमयं देवमपां पूर्णेनाञ्जलिना यजन्ते आपः पुरुषवीर्यास्थ पुनन्तिर्भूर्भुवः सुवः तानः पुनीतामिवग्निः स्पृशतामात्मना भुव इति एवं पुरस्ताच्छीरोदात् परित उपवेशितः शाकद्वीपो द्वात्रिंशल्लक्षणयोजनायामः समानेन च दधिमण्डोदेन परीतो यस्मिन् शाको नाम महिरुहः स्वक्षेत्रव्यपदेशको यस्य महासुरभिगन्धस्तं द्वीपमनुवासयति तस्यापि प्रयव्रत एवाधिपते नाम्ना मेधातिथिः सोऽपि विभज्य 7 वर्षाणि पुत्रनामानि तेषु स्वात्मजान् पुरोजव मनोजव पवमान धूम्रानीकचित्ररेफ बहुरूप विश्वधार संज्ञान् निधाप्याधिपतीं स्वयं भगवत्यनन्त आवेशतमतिस्तपोवनं प्रविवेश एतेषां वर्षमर्यादा गिरयो नद्यश्च 7 ईशान उरुशृङ्गो बलभद्रः शतकेसरः सहस्त्रस्त्रोतो देवपालो महानस इति अनघायुर्दा उभयस्पृष्टिरपराजिता पंचपदी सहस्रस्तुतिर्निजधृतिरिति तद्वर्ष पुरुषारत व्रत सत्यव्रत दान व्रतानुव्रत नामानो भगवन्तं वायवात्मकं प्राणायाम विधूत रजस्तमसः परमसमाधिना यजन्ते अन्तः प्रविश्य भूतानि यो विवर्त्यात्मकेतुभिः अन्तर्यामीश्वरः साक्षात् पातु नो यद्वसे स्फुटम् एवमेव दधिमण्डोदात् परतः पुष्करद्वीपस्ततो द्विगुणायामः समन्तत उपकल्पितः समानेन स्वादुदकेन समुद्रेण बहिराव्रतो यस्मिन् बृहत्पुष्करं ज्वलनशिखामलकनकपत्रायुतायुतं भगवतः कमलासनस्याध्यासनं परिकल्पितं तद्वीपमध्ये मानसोत्तरनामैक एवार्वाचीन पराचीन वर्षयोर्मर्यादा चलो यत् योजनोच्छायायामो यत्र तु चतुर्षु दिक्षु 4 पुराणि लोकपालानामिन्द्रादीनां यदुपरिष्टा सूर्यरथस्य मेरुं परिभ्रमतः संवत्सरात्मकं चक्रं देवानामहोरात्राभ्यां परिभ्रमति तद्वीपस्याप्यधिपतिः प्रयव्रतो वीतिहोत्रो नामैतस्यात्मजौ रमणकधातकी नामानौ वर्षपति नियुज्य स स्वयं पूर्वजवद भगवत्कर्मशील एवास्ते तद्वर्ष पुरुषा भगवन्तं ब्रह्मरूपिणं सकर्मकेण कर्मणाराधयन्तीदं चोदाहरन्ति यत्तत्कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनोचयेत् एकान्तमद्वयं शान्तं तस्मै भगवते नम इति ऋषिरुवाच ततः परस्ताल्लोकालोकनामाचलो लोकालोकयोरन्तराले परित उपक्षिप्तः यावन्मानसोत्तरमेरुवोरन्तरं तावती भूमिः काञ्चन्यन्यादर्शतलोपमा यस्यां प्रहितः पदार्थो न कथञ्चित् पुनः प्रत्युपलभ्यते तस्मात् सर्वसत्त्वपरिहतासीत् लोकालोक इति समाख्या यदनेनाचलेन लोकालोकस्यान्तर्वर्तिनावस्थाप्यते स लोकत्रयान्ते परित ईश्वरेण विहितो यस्मात् सूर्यादीनां ध्रुवापवर्गाणां ज्योतिर्गणानां गवस्तयोर्वाचीना स्त्रीलोकाना वितन्वाना न कदाचित् पराचीना भवितुमुत्सहन्ते तावदुन्नः नायामः एतावाल्लोकविन्यासो
मानलक्षणसंस्थाभिर्विचिन्तितः कविभिः स तु 50 कोटिगणस्तस्य भूगोलस्य तुरीयभागोऽयं लोकालोकाचलः तदुपरिष्टाच्चतुस्रसुवासा स्वात्मयोनिनाखिलजगद्गुरुणाधिनिवेशिता ये दुरदपतय ऋषभः पुष्करचूडो वामिनो पराजित इति सकललोकस्थितिहेतवः तेषां स्वविभूतीनां लोकपालानां च विविधवीर्योपवृहणाय भगवान् परममहापुरुषो महाविभूतिपतिरन्तर्याम्यात्मनो विशुद्धसत्त्वं धर्मज्ञानवैराग्यैश्वर्याद्यष्टमहासिद्ध्युपलक्षणं विश्वक्सेनादिभिः स्वपार्षदप्रवरैः परिवारितो निजवरायुधोपशोभितैर्निजभुजदण्डैः सन्धारयमाणस्तस्मिन् गिरिवरे समन्तात् सकललोकस्वस्त्य आस्ते आकल्पमेवं विसमगत एष भगवानात्मयोगमायया विरचित विविधलोकयात्रा गोपीथायेत्यर्थः योऽन्तर्विस्तार एतेन ह्यलोकपरिमाणं च व्याख्यातं यद् बहिर्लोकालोकाचलात् ततः परस्ताद्योगेश्वरगतिं विशुद्धामुदाहरन्ति अण्डमध्यगतः सूर्यो द्यावा भूम्योर्यदन्तरम् सूर्याण्डगोलयोर्मध्ये कोट्यास्योः 25 मृतेण्ड एष एतस्मिन् यदभूत्ततो मार्तण्ड इति व्यपदेशः हिरण्यगर्भो इति यद् हिरण्याण्डसमुद्भवः सूर्येण हि विभज्यन्ते दिशः खन्द्योर्महीभिदा स्वर्गापि वर्गौ नरकारसौ कांसि च सर्वसः देवतिर्यं मनुष्याणां सरीसृपसविरुधां सर्वजीवनिकायानां सूर्य आत्मा जगीश्वरः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भुवनकोशवर्णने समुद्रवर्षसन्निवेशपरिमाणलक्षणो 20ोऽध्यायः। श्रीकृष्णार्पणमस्तु।